ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं। पवित्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरां वृद्धिमनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम्। नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभाम्। शीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं। पवित्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरां वृद्धिमनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम्। नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभाम्। शीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं। पवित्रताधुरीणां त्वां नमामि जनकात्मजाम्।
अनुग्रहपरां वृद्धिमनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम् नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां शीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं पवित्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरां वृद्धिमनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम् नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां शीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं पवित्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरां वृद्धिमनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम् नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं नमामि विश्वजननीं
रामचन्द्रेष्टवल्लभाम् सीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं। पवित्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरामृद्धिमनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम्। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभाम्। सीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं। पवित्रताधुरीणां त्वां नमामि जनकात्मजाम्। अनुग्रहपरामृद्धिमनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम्। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयं। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभाम्। सीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं। भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां।
पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं पवित्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धिमनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम् नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयम् नमामि चन्द्रनिलयां शीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां शीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा। ॐ अथ श्री जानकी स्तुतिः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं पवित्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धिमनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपामुमारूपा नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभाम् नमामि चन्द्रभगिनीं शीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयम् नमामि चन्द्रनिलयां शीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां शीतां सर्वान्नवाद्याङ्गी भजामि सततं हृदा।